आगे जय जगन्नाथ। हरि बोला, हरि बोला, हरि हरि बोला, हरि हरि बोला, हरि बोला, हरि हरि बोला, हरि हरि बोला। गणपतये नमः। सद्ये मत्स्यं मृतं ददि मधुरजतं कंचनं शुक्रधन्यं तामणिज्वलजा सुखपिकनकुला कुर्वन्तु ते मङ्गलम्। ओम श्री परमात्मने नमः। अथो पंचदशोऽध्यायः। श्री पुरुषोत्तमयोगो। श्री भगवानुवाच ऊर्ध्वमूलमधः शाखमस्मत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित् अधश्च ऊर्ध्वं प्रसुता तस्य शाखा गुणप्रवर्धा विषयप्रवालाः अधश्च मूलानि निसन्ततानि कर्मानुबन्धेन मनुष्यलोके नरोपमश्वेह तथोपलभ्यते नन्दो न चाति न च सम्प्रतिष्ठा ततः पदं तत्परिमागिताभ्यं यस्मिन् गतानानि वर्तन्ते परमं मम ममैवांशो जीवलोके जीवभूता सनातनः मनसष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति तत्तेन हरि बोलो, हरि हरि बोलो, हरि हरि बोलो। भूतानि धारय यहमोजसा पुष्णामि चौषधी सर्वा सोमभूत्वा सात्मकः अहं वैश्वानरो भूत्वा प्राणिनं देहमाश्रितः प्राणपानस्तमायुक्तावयमन्यं चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्ट मतः स्मृतिज्ञानपमोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वावैमं पुरुषो लोके क्षरश्चाक्षर एव च क्षरः सर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्या परमात्मेतु ध्रावतः जो लोकोत्रयमाविश्य विभर्ता वय ईश्वरः यस्मात्खरमतीतोः मक्षरादपि चोत्तमः इति च प्रथिता पुरुषोत्तमं जो मामेवमसम्मूढो जानाति पुरुषोत्तमं स सर्वं भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रे मिदमुक्तो मया नघ। नमः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाश हे लक्ष्मीकान्तं तुभ्यं नमामि हे शान्तकारं तुभ्यं नमामि। श्रीकृष्णार्पणमस्तु।